नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः इति 30तमः श्लोकः। 13 श्लोक विष्णुसहस्रनाम। तत्र बाहूनि नामानि सन्ति। अत्र 5 6 7 8 9 10 11 12 नामानि सन्ति। 12 नाम है अस्मिन् श्लोके। उपेन्द्रः, वामनः, प्रांशुः, अमोघः, शुचिः, ऊर्जितः, अतीन्द्रः, संग्रहः, सर्गः, धृतात्मा, नियमः, यमः इति नामानि 12 नामानि। 12 नाम। अधुना गतदिने पुनर्वसुः इति एकं नाम चर्चितमासीत्। तद्विषये किञ्चित् पश्यामः। पुनर्वसुः इति पुनः पुनः क्षेत्रे वसति इति पुनर्वसुः। बार बार यः पुनः पुनः शरीरे निवासं करोति। यथा राम शरीरे आगच्छति कृष्ण शरीरम् इति पुनः पुनः शरीरे निवसति इति एकं। पुनः क्षेत्र रूपे अस्मिन् शरीरे चैतन्य रूप क्षेत्रज्ञो भूत्वा सर्व क्षेत्रेषु यह वसति, सारे क्षेत्रों में, सभी क्षेत्र में, क्षेत्रम नाम स्थानं शरीरम् इत्येव अर्थः। इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते इति क्षेत्र क्षेत्रज्ञ योगः इति भगवद्गीतायाम् अध्यायः अस्ति। भगवद्गीता में एक अध्याय है क्षेत्र क्षेत्रज्ञ योगः। तत्र इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रं शरीरं यः जानाति सः क्षेत्रज्ञः इति विषये तत्र भगवद्गीतायां श्रुतं। पुनः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। सभी क्षेत्रों में, सभी शरीरों में जो क्षेत्रज्ञ है, शरीर को जानने वाला व्यक्ति है, यह क्षेत्रज्ञः अस्ति सः अहमेव अस्मि। क्षेत्रज्ञं चापि मां विद्धि। अहमेव यत् चैतन्यमस्ति अहमेव क्षेत्रज्ञः इति तत्र उच्यमानम् आसीत्। तदेव अस्ति पुनर्वसुः। पुनः पुनः क्षेत्रे निवासं, शरीरेषु वसति, ज्ञान रूपत्वेन, क्षेत्रज्ञ रूपत्वेन निवसति। क्षेत्रज्ञ रूप से वो रहता है, इसीलिए तत्र पुनः पुनः वसति इति पुनर्वसुः इति। यथा वसु शब्दस्य किं वसु इति किं वदति इति पश्यामः। वसु शब्दः, वसु इति शब्दस्य अर्थः धने, रत्ने, वृद्ध्यौषधे, स्वर्णे। स्वर्ण, स्वर्ण के लिए वसु कहते हैं। स्वर्णार्थम, सूर्यार्थम अपि वसुः इति। रश्मौ एवं बहवः अर्थाः सन्ति। बहुषु अर्थेषु वसु शब्दस्य प्रयोगः अस्ति। वसुः, वसु, वसति इति वसुः। पुनर्वसुः, पुनः इति शब्दस्य अर्थः पुनः पुनः इति अर्थे अस्ति। पुनः, वारं वारं, भूरि भूरि। तत्र वसति अनेन इति वसुः। इसके द्वारा जो वसन करता है तत्र वसु, वसु इति। वसुः, वसति इति वसुः। वक, वकवृक्षः, अनलः, अग्निः अपि वसुः इति शब्देन उच्यते। अग्नि को भी कहते हैं। रश्मिः, सूर्य रश्मिः। गणदेवता विशेषः, कश्चन देवता विशेषः, किसी देवता के नाम है वसुः इति अमरकोशे अस्ति। स च अष्टसंख्यातः, 8 वसु कहा जाता है। धरो ध्रुवश्च सोमश्च विष्णुश्चैवानिलो नलः
प्रत्यूषश्च प्रभासश्च वसवो वसवोष्टौ क्रमात् स्मृताः। अष्ट वसुओं को क्रम से स्मरण ऐसा किया गया है। धरः, धरः इत्युक्ते पृथ्वी, ध्रुवः ध्रुव नक्षत्रम, सोमः चंद्रः, विष्णुः सूर्यः, विष्णुश्चैव, अनलः अग्निः, अनिलः वायुः, प्रत्यूषश्च, प्रत्यूषः इत्युक्ते अहं न जानामि, प्रभासः प्रकाशः इति। एते सर्वे अष्टवसवः, आठ वसु एवं इत्युक्ते एते वसन्ति इति वसवः, वसु इति, यहाँ आठ वसु रहते हैं एवं। इति भारतः, भरतः, भरतः एवं वदति। दक्षो द्वितीय जन्मानि षष्ठमन्वन्तरे असिक्र्यां पत्न्यां पृष्टिकन्यां दक्षस्य पुत्राः इति वसवः, दक्ष के पुत्र षष्ठकन्यां जनयामास, ताः प्रजाः पतिभ्यो दत्तवान्, धर्माय दश, तासाम् एवं तत्र वसुः इति स्त्रीलिंगेपि शब्दः अस्ति। वसुः नाम दीप्तिः, प्रकाशः, वृद्धौषधं, किमपि औषधम् इत्यपि अस्ति। पुनः शब्दरत्नावलिः एवं वदति। वसुः इति मधुरम् इत्यपि अर्थः अस्ति। शुष्कं, मधुर, शुष्क एवम् अस्ति। पुनर्वसुः इत्युक्ते पुनः पुनः वसति इति पुनर्वसुः इति शब्दः। अधुना तदेव पुनर्वसु इति शब्दः कोशे लभ्यते वा पश्यामि। पुनर्वसु इति कोशे अस्ति। विष्णु विश्वयोनिः पुनर्वसुः इति विष्णुसहस्रनाम्नि अस्ति। पुनः पुनः सर्वशरीरेषु क्षेत्रज्ञरूपेण वसति इति पुनर्वसुः। द्वे शिये च अश्विन्यवधिके सप्तमे तृतीये नक्षत्रे, तत्र अश्विनी भरणी कृत्तिका रोहिणी मृगशिरा आर्द्रा पुनर्वसु इति सप्तम नक्षत्रमस्ति, सातवां नक्षत्र है पुनर्वसु इति। कन्यायनो मुनौ लोकमेदे अश्विन्यादिषु मध्ये सप्तम नक्षत्रम् अस्ति। तदीयाद्यचरणत्रयं मिथुन राशि घटकं, मिथुन राशौ तत् भवति नक्षत्रम् इति। शेषपादस्तु कर्का राशि घटकः। प्रथम चरणः पुनर्वसु नक्षत्र के प्रथम चरण मिथुन राशि, शेष चरण कर्काटक राशि में रहता है एवं किमपि अस्ति। तस्य द्विवचनान्तत्वात् तत्र पुनर्वसौ कृतौ विप्रः इत्यादि योगात् नक्षत्रार्थे। अस्तु, एवम् अस्ति। पुनः नक्षत्र विषये यदि पश्यामः, पुनर्वसु शब्द को नक्षत्र के रूप में हम देखते हैं तो श्रूयते खलु ध्वनिः? नक्षत्रं, नक्षत्रस्य विषये यदा वदन्ति, यथा प्रत्येकस्य नक्षत्रस्य कश्चन वृक्षः भवति, प्रत्येक नक्षत्र का एक अभिमानी वृक्षः भवति, पुनः देवता भवति इति। यथा अश्विनी नक्षत्रस्य अश्विनी कुमारौ देवता रूपेण भवतः इति। अश्विनी नक्षत्र के दो देवता अश्विनी कुमार होते हैं। पुनः तस्य वृक्षः कारस्करः इति एवं वदन्ति। तर्हि अधुना पुनर्वसु इति वृक्षस्य दितिः इति, अदितिः इति तस्य देवता, देवतानां माता अस्ति खलु अदितिः इति तस्य देवता। उदाहरणार्थम् अहम् अधुना पश्यामि फोन स्क्रीन मध्ये, अधुना दृश्यते वा? अत्र पुनर्वसु नक्षत्रम् इति अस्ति। अत्र दितिः इति एतस्य बैम्बू वंशवृक्षः, एतस्य अभिमानी वृक्षः इति वदन्ति पुनर्वसु इति। एतत् किमर्थम् इत्यादि अस्माभिः ज्ञातव्यम्। पित्तसमस्याहरं भवति एतत् इति। पुनर्वसु नक्षत्रम् एवं भवति, दृश्यते खलु? दृश्यते, तस्य गणः एवं भवति। तत्र भूमेः क्रान्तिवृत्तात् उत्तरभागे भवति, 6 डिग्री दूरे भवति इति, उत्तरे।
एवं तत्र उच्यते। अधुना वयं एतत् पश्यामः, पुनर्वसुः इति अस्य नाम। पुनः पुनः वसति, पुनर्वसुः इति। अधिकम ज्ञातुम पर्याप्तम ज्ञानम नास्ति, अधिक जानने के लिए पर्याप्त ज्ञान नहीं है, इसीलिए इतना जानकर हम आगे बढ़ते हैं। उपेन्द्रो वामन प्रांशुरमोघ शुचिरूर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः। अत्र उपेन्द्रः इति नाम। उपेन्द्र इति नाम श्रुते सति बाल्यादारभ्य कर्णाटकदेशे कश्चन नायकः अस्ति, नायकनटः, फिल्म एक्टर उपेन्द्र इति। वयं तो तदेव श्रुतं, वही सुने थे पहले से। उपेन्द्रो नाम एषः, उपेन्द्र मतलब यही है, ये जो फिल्म एक्टर अस्ति सः एव उपेन्द्रः इति। किन्तु उपेन्द्र इति नाम अपि संस्कृतनाम किमर्थं स्थापयन्ति? एतत्तु विष्णोः नाम अस्ति, विष्णु का ही नाम है। यथा भारते देवतानां नाम स्थापनम अभ्यासः अस्ति, सर्वेषां गृहे, सभी घरों में देवतानामेव नाम भवति। तर्हि उपेन्द्रः इति एकं नाम तथा श्रुतं। तद्विहाय अन्यथा वयं न जानीमः। इन्द्रः इति शब्दं यदा शृणुमः, पौराणिककथाः स्मरणे आयान्ति। इन्द्रशब्देन, इंद्र शब्द से पौराणिक कथा स्मरण में आते हैं। उपेन्द्रः नाम असिस्टेंट उपेन्द्रः इंद्र इति वा? अथवा क्षम्यताम् उपेन्द्रः उप इन्द्रः इन्द्रस्य उपरि अपि गच्छति कियत् उपरि नास्ति। यथा दौष्ट्यम् इन्द्रस्य समीपं सः भवति इति उपेन्द्रः इति। उदाहरणार्थम् उपवनम् इति बृहत् भवति। उपवनम् इत्युक्ते वनसदृशं, वनस्य समीपं वनसदृशं दृश्यते इति उपवनम् इति। नेत्रम् इति अस्ति, तस्यैव एकं नेत्रवत् किमपि योजयामः चेत् उपनेत्रम् इति, ग्लासेस् उपनेत्रम् इति उच्यते। उपवचनम्, उपदेशः, देशः इति एकः भवति, उपदेशः इति द्वितीयं भवति। उप इति उपसर्ग, उपसर्गः इति एकम् अस्ति। उप एक उपसर्ग है, तस्य योजनेन अर्थः किञ्चित् भिन्नं भवति। उपासना, उप आसनम्, उप आसनम्, आसन समीपे स्थानम्, उपासनम् इति। उप उपवनम्, उपायनम्, उपायनम् इति गिफ्ट इत्युक्ते उपायनम् एवम् अर्थे अस्ति। तर्हि उपेन्द्रः इति। इन्द्रः इति शब्दस्य अर्थः राजा इति अस्ति, अधिपतिः इति अस्ति, इत्यादि अस्ति। तर्हि अधुना भाष्ये पश्यामः, भाष्ये में देखते हैं, अनन्तरं भाष्यं दृष्ट्वा अनन्तरं कोशे पश्यामः किमस्ति इति। सामान्यतया उपेन्द्र इति शब्दस्य सामान्यार्थं वयम् एतावत् जानीमः, इतना हम जानते हैं। इन्द्रमुपगतो अनुजत्वेनेति उपेन्द्रः। इन्द्रमुपगतो, इन्द्रस्य समीपं गतः, अनुजत्वेन, भाई जैसा, अनुज के जैसा, अनुजत्वेन इंद्र समीपं भवति, ब्रदर ऑफ इंद्र इति। उपेन्द्रः यद्वा उपरि इन्द्रः, उपरि इन्द्रः, उपरि इन्द्रादपि उपरि इति उपेन्द्रः इत्यपि अस्ति। इन्द्राद् उपरि उपेन्द्रः इत्यपि नाम। तर्हि श्लोकः एवमस्ति एकः, ममोपरि यथेन्द्रस्त्वं स्थापितो गोभिरीश्वरः उपेन्द्र इति कृष्णत्वं गास्यन्ति भुवि देवताः इति। तत्र कृष्णस्य तत्र स्तुतिः श्लोके क्रियते इंद्रेण। इंद्र कृष्ण की स्तुति करता है। ममोपरि यथेन्द्रस्त्वं, मेरे ऊपर, मम उपरि अपि त्वम् इंद्रः, अहमेव इंद्रः, सर्वदेवतानाम् अधिपतिः। तर्हि
मम उपरि त्वमिन्द्रः, ममोपरि यथेन्द्रस्त्वं स्थापितो गोभिरीश्वरः। हम्म, एतत् गौः एवं स्थापितम् अस्ति, मम भवताम् उपरि अपि अहम् इन्द्रः इति। उपेन्द्र इति कृष्ण त्वां गायन्ति भुवि देवताः। उपेन्द्र इति, हे कृष्ण, त्वाम उपेन्द्र इति भुवि देवताः गायन्ति। भुवि सारे देवताएं उपेन्द्र नाम से तुम्हें गान करते हैं। एवं हरिवंश इति एकः ग्रन्थः अस्ति, तत्र उपेन्द्र इति शब्दस्य एवं अर्थः अस्ति। हम्म। अधुना एकवारम् उपेन्द्र इति शब्दं कोशे अन्विषामि। उपेन्द्र इति शब्दः लब्धः। हम्म। कोशस्य उद्घाटनं कुर्वन् अस्मि, कोशे अन्विष्टमस्ति। उपेन्द्रः पुल्लिङ्गस्य शब्दः। इन्द्रमुपगतः, कश्यपादृशेः अदितौ वामनावतारे इन्द्रस्यानन्तरं जातत्वात् तथा त्वम् इति। कश्यपादृशेः, कश्यप ऋषि के द्वारा, कश्यपादृशेः अदितौ, अदिति के अंदर अदितौ, अदितौ वामनावतारे, वामनावतारे इंद्रस्य अनंतरम, वामन के अवतार में इंद्र के बाद जन्म जो पाता है वह तथा त्वम् इति उपेन्द्रः। विष्णुः इत्यमरः। उपेन्द्रस्या परां व्युत्पत्तिमाह हरिवंशे ममोपरि यथेन्द्रस्त्वं, वही मैंने पढ़ा अभी, अधुना तदेव पठितम्। तथा च भागवते, भागवते एवमस्ति, कश्यपस्यादितेः प्रीत्यै सर्वभूत भवाय च लोकानां लोकपालानां लोकानां लोकपालानाम् अकरोत् वामनं पतिम्। यथा कश्यपस्य अदितेः प्रीत्यै सर्वभूतभवाय च, सारे कश्यप अदितयोः अदितेः प्रीत्यै सन्तोषाय, सर्वभूतभवाय च सर्वेषां भूतानां पालनार्थं च, लोकानां लोकपालानाम् अकरोत् वामनं पतिं। वेदानां सर्वदेवानां धर्मस्य यशसः श्रियः मङ्गलानां व्रतानां च कल्पं स्वर्गापवर्गयोः उपेन्द्रं कल्पवाञ्चक्रे पतिं सर्व विभूतये। एतत् सर्वं प्राप्तुं श्रेयः, वेदानां धर्मस्य यशः श्रियः, एतत् सर्वं प्राप्तुं उपेन्द्रस्य कल्पना तत्र कृता। उपेन्द्रस्य कल्पना नाम रचना। कल्पवाञ्चक्रे पतिं सर्वविभूतये। एतादृशं सर्व तदा सर्वाणि भूतानि भृशं मुमुदिरे नृपा। तदा सर्वाणि भूतानि, यदा उपेन्द्रस्य रचना जाता तदा सर्वभूतानि मुमुदिरे सन्तोषेण अभवन् इति, सन्तोषम् अप्राप्नुवन् इति, उपेन्द्रस्य जन्म जन्म अनन्तरम् इति। तर्हि एवम् उपेन्द्रः इति अमरकोशे विष्णुर्नारायण उपेन्द्रो इन्द्र इत्यादि तत्र नामानि सन्ति। विष्णुः नारायणः कृष्ण वैकुण्ठो विष्टरश्रवस् दामोदरो हृषीकेशः केशवो माधवस्वभूः दैत्यारिः पुण्डरीकाक्षो गोविन्दो गरुडध्वजः। ये सब इंद्र से तत्र। एवं जनार्दन उपेन्द्र इंद्र वरज, इंद्र वरज इंद्रावरज चक्रपाणिश्चतुर्भुज इत्यादि नामानि एवं उपेन्द्रः इति अत्र नाम अमरकोशे अस्ति, अमरकोश में भी है। पत्नी लक्ष्मी इति उपेन्द्रस्य। जनकः वसुदेवः, विष्णुलाञ्छनम् इत्यादि तत्र अस्ति। उपेन्द्रः इति तदेव। इन्द्रः इति शब्दस्य अर्थं यदि जानीमः तर्हि इन्द्र इन्द्र इति शब्दः किं वदति। अनन्तरं वामनः इति आगच्छति। वामनः नाम कश्यप अदितेः पुत्रः वामनः इति।
कश्यप और अदिति के पुत्र वामन है। बलिचक्रवर्ते है तत्र उद्धारार्थं सः आगतः। दानार्थं सः दातुं यदा इच्छति तर्हि सर्वं सः स्वीकरोति। तर्हि उपेन्द्रः वामनः प्रांशुः। अधुना इन्द्रशब्दस्य अर्थः इन्दतोति। इन्दतोति इति परमेश्वर्ये तस्मात् रन् प्रत्ययः। इति परमेश्वर्ये इद इद इन्दतो इन्दतोति इति किमपि अस्ति। इति इत्युक्ते परमेश्वरं। देवराजः इति एकं नाम। स तु अदितिपुत्रः, अदिति के पुत्र हैं। पूर्व दिक्पतिः, पूर्व दिक्पतिः इन्द्रः, पूर्व दिशः राजा अधिपतिः इति। तस्य भार्या शची। पुत्राः पुत्राः जयन्तः, ऋषभः, मीढ्वांशः इत्येवम् अस्ति। पुरी, अमरावती, तस्य नगरस्य नाम अमरावती इति इन्द्रस्य। वनं नन्दनं, नन्दनवनम् इति तस्य वनमस्ति तस्य। तत्पर्यायाः मरुत्वान्, मघवः, विडोजाः इत्यादि तस्य बहूनि नामानि सन्ति। 55 नामानि अत्र दत्तानि। 55 नेम यहाँ दिया गया है। सहस्राक्षः, तपस्तक्षः, प्राचीनवहिः, अर्हः, पुलोमारिः, पूर्वदिक्पतिः, नाकनाथः। नाकनाथः इत्युक्ते स्वर्गनाथः, देवताधिपः, पर्यण्यः इति किमपि बहूनि नामानि सन्ति शब्दरत्नावल्यां। शब्दरत्नावली में इंद्र के लिए बहुत सारे नाम हैं। 14 नाम भेदाः। इंद्रश्च विश्वभुज्ञेयो इत्यादि तत्र 14 नामानि सन्ति। एवम् इति इंद्रो मायाभिः पुरुरूपयीयते इति। श्रेष्ठः, प्रथमः, यथा नरेन्द्रो राजा इत्यादि तत्र नामानि सन्ति। इन्द्रशब्दस्य बहवः तत्र विषयाः उल्लेखाः सन्ति। बहुत सारे विषय हैं इंद्र शब्द के ऊपर। अध्ययनं नास्ति, अधुना अग्रे गच्छामः। उपेन्द्रः, एक उपेन्द्र है। अधिपतिः, सर्वाधिपतिः इति एकः अर्थः, अथवा इन्द्रस्य अनुजः इत्यपि, अनुजरूपेण आगतः इत्यपि वा। वामनः इति, वामनः नाम, वामनः इति शब्दस्य यदा कथायां श्रुतं, बाल्ये मया श्रुतं कथायां, किं बलिचक्रवर्तेः उद्धारार्थं सः आगच्छति। शुक्राचार्यः दानं दातुं निराकरोति, तथापि बलिचक्रवर्तिः अहं ददामि, तेजोवान् ब्राह्मणः इति मत्वा सः दानार्थं तत्र पदत्रयं सः इच्छति। यदि एषः दातुम् इच्छति मुक्तरूपेण, सः सर्वम् आवरणं करोति इति। एतस्य विषये एवम् उच्यते, यदि हृदये भगवतः कृते, वयमपि बलिचक्रवर्तिवत् भूत्वा अस्माकं हृदये भगवतः कृते पादत्रयं स्थापयितुमपि यदि अवसरं दद्मः, 3 पाद देने के लिए भी अवसर देते हैं, तो सः त्रिविक्रमो भूत्वा संपूर्णं शरीरम् आवृणोति। पादत्रयम् इत्युक्ते स्थानं किंचित प्रयच्छामः चेदपि, थोड़ा भी स्थान दे दिया तो भगवतः कृते प्रीतिं किंचित दद्मः चेदपि सः आवृत्य संपूर्णं प्रीतिं ददाति। इत्युक्ते पूरा वो व्याप्त कर लेता है। एवं किंचिदपि स्थानं दद्मः चेत् संपूर्णं सः वशं करोति इति। तथैव एवं वामनः इति, वामयति, वमति वा मदमिति। वामयति, वमति वा मदमिति। वामयति इत्युक्ते नाशयति, वमति प्रेषयति, त्यागं करोति इति वा। मदं वामयति, मद को जो वमन करता है वह वामन, वामनः इति। तर्हि दक्षिण
दिग्गजः इति एकः गजः अस्ति। दक्षिण तत्र पृथिवीं धारणं करोति, पृथ्वी को एक गज धारण करता है, उसको वामन गजः इति, दक्षिण दिग्गजः, दक्षिण दिशः उम्, तत्र धारणं करोति इति, दक्षिण दिग्गजः इति, दिग्गजः भागवते। तदुपरिष्टात् चतसृष्ट्वा शाश्वात्मा योनिनाखिल जगद्गुरुणा विनिवेशिता ये तत्र वामनो पराजित इति सकललोकस्थितिहेतवः इत्युक्ते दिग्गजाः तेषां नाम अत्र उक्तं, वामनः अपराजितः इत्येवं, लोकस्थिति अर्थं तेषां तेषां प्रामुख्यमस्ति। पुनः वामनः इति शब्दस्य अर्थः ह्रस्वः, शार्ट् इत्यपि अर्थः अस्ति, शार्ट् वामनः। उन्नतः इत्युक्ते टाल् इति, वामनः शार्ट् ह्रस्वः इत्यमरः। यथा रघु यथा च तत्रैव प्रांशुलभे लभ्ये फले अंकोठवृक्षः, कोऽपि वृक्षस्य नाम अस्ति अंकोठवृक्षः। हरिः इत्यपि नाम, उपेन्द्रो वामनः प्रांशुः इति, वामदेवश्च वामश्च प्राग् दक्षिणश्च वामनः इति श्लोकाः सन्ति। एकेनाङ्गेन हीनेन भिन्नेन च विशेषतः यमजं वाजिनं विन्द्याद्वामनं वामनाकृतिम् इत्युक्ते तत्र एकेनाङ्गेन हीनेन, यदि एकः अङ्गनः हीनः अस्ति, भिन्नेन च विशेषतः, यदि भिन्नमस्ति, भिन्नं नाम टूट गया, यदि भिन्नमस्ति, यमजं वा अजिनं, यमजं वा अजिनम् इत्युक्ते वामनशब्दस्य कुत्र कुत्र प्रयोगः, एकः अङ्गः न्यूनः अस्ति चेत् वामनः इति उच्यते, हि भिन्न अङ्गः अस्ति चेत् वामनः, अथवा यमजः यमजं यम् अजम् अजः अस्ति चेत्, यस्य जन्म नास्ति तस्यापि वामनः इति, वा अजिनं विन्द्याद् वामनं वामनाकृतिं, वामनाकृति ये अपि अस्ति चेत्, छोटा शार्ट् तस्य आकारः अस्ति चेदपि वामनः इति उच्यते। पुनः भुजङ्गभेदः, एकः सर्पस्य अपि नाम अस्ति वामनः इति। कालियो मणिनागश्च नागश्चापूरणस्तथा नागस्तथा पिञ्जरक एलापत्रोऽथ वामनः इति, वामनः इति तत्र एवं नाम अस्ति। तर्हि वामनः अतिक्षुद्रः नीचः इत्यपि अर्थः अस्ति। वामनः इत्युक्ते नीचः, खर्वः, ह्रस्वः, नीचः, क्षुद्रः, खर्वः, ह्रस्वः। अनुच्च, उच्च नहीं है, अनुच्चः, अनायतः, जटाधरः इति सः वदति, जटाधरः एतत् सर्वम् अवदत्। तर्हि वामन शब्दस्य अर्थः एवं प्राप्तं, ह्रस्वः इत्यादि इत्यादि इत्यादि, शार्ट, डिप्रेस्ड, लो, लो, बेस, पुनः अ ट्री, अ फीमेल ड्वार्फ, sort of woman, a disease of the vagina, ये मेरे। पुनः वामना इत्यस्य विष्णुः इत्यपि अस्ति नाम, विष्णु इत्यपि अस्ति। पुनः द एलिफेंट साउथ, तत्र दक्षिणदिशः दिग्गजः इत्यपि, एवं बहवः अर्थाः वामनशब्दस्य अस्ति। तर्हि वामनः इति अत्र किं, कः वामनः इति, यथा वामनावतारस्य विषये दशावतारेषु शृणुमः, दशावतारों में सुनते हैं वामन, सः अस्ति। पुनः सः नीचः अस्ति वा, तत्र तस्य आकृतिः लघु अस्ति वा इति,
तथा चेत् न सः वामनः किन्तु त्रिविक्रमः इति। वामन होते हुए अणोरणीयान् महतो महीयान् इति उच्यते खलु। अणु से भी वो अणु है इत्युक्ते लघुना अपि लघुः अस्ति, महता अपि महान् अस्ति इति। लघुना अपि लघुः, महता अपि महान्, छोटे से भी छोटा, बड़े से भी बड़ा है वो। यथा वामनः इति लघुरूपेण स्वीकुर्मः चेत् वामनः तत्र मदम वाम वमति, मद को दमन करता है, इसीलिए भी वो वामन है। अ, तथा त्रिविक्रमो भूत्वा संपूर्णं लोकं सः वशं करोति इत्यपि वामनः इति। प्रांशुः इति अग्रिमनाम अस्ति। इत्यादि नामानि श्वः चर्चां कुर्मः। प्रांशुः बलिं वामनरूपेण याचितवान् इति वामनः। संभज संभजनीय इति वा वामनः। मध्ये वामन मासीनम विश्वे देवा उपासते। बीच में वामन को रखकर विश्वे देवता उपासना करते हैं। एवं तत्र इति मंत्रवर्णात् प्रांशुः इति शब्दस्य स एव जगत्त्रयं क्रममाणः प्रांशुरभूदिति प्रांशुः। अस्तु, प्रांशु इत्यादि शब्दान् श्वः पश्यामः, कल देखते हैं। अभी यहाँ समाप्त करते हैं। अत्र भवतु। अस्तु वा? अस्तु, धन्यवादः। तथा सम्यक् न वदामि, यथा सम्यक् रूपेण हृदये गन्तुं, हृदय में जाने के लिए अथवा जीवनमेव परिवर्तितुं मयि अपि तत्र धारणम् अपेक्षते। उस अर्थ को धारण करके यदि बोलता हूँ तर्हि अच्छे से ग्रहण होगा। नहीं तो मम स्थितिः तथा सम्यक् नास्ति, उत्तमं नास्ति। नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन। यह आत्मा प्रवचन से नहीं मिलता है, न मेधया बुद्धि के द्वारा नहीं मिलता है, कितना भी बुद्धि दौड़ाएंगे नहीं मिलेगा, न बहुना श्रुतेन कितने बार भी सुने नहीं मिलेगा इति स्थितिः अस्ति। अतः तर्हि कथम ज्ञायते, ये इन शब्द का अर्थ कैसे हम जान सकते हैं? अनन्यया भक्त्या एव ज्ञातुं शक्यते इति महतां जनानाम् उपदेशः, बड़े लोगों का उपदेश है, तस्य अनुसरणं कर्तव्यं केवलं। भवतु। क्षम्यतां, श्रीकृष्ण। अस्तु। वदतु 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 कृपया। मम भूयते यद् भवान् कानिचन नक्षत्राणि नामानि वदन् अस्ति। वामनः पुनर्वसु वसति। वामनः इति नक्षत्रनाम नास्ति, पुनर्वसु नक्षत्राणां नाम अस्ति। पुनर्वसु इति एकः नक्षत्रमस्ति। 27 नक्षत्र तत्र प्रमुखाः। तत्तु पूर्वस्मात् पश्चिमपर्यन्तं तत्र भ्रमति। तत्र वामनः इति। वामनः यदि यदि एकस्य दिवस्य नामः भवति, किञ्चित् नास्ति, दिनस्य महत्त्वमस्ति। नाम नास्ति। वामनः इति एकः अवतारः विष्णोः। अवतार विष्णोः विष्णुः यत् अवतारः। पदं गच्छति, तर्हि महत् कार्यं यथा करोति सः अस्ति। सः बलिचक्रवर्तिः महान् राजा आसीत्, बिग् किङ्ग्। सः दानं दातुम् इच्छति। दानं दातुं यदा इच्छति तदा वामनः तत्र तस्य समीपं दानं स्वीकर्तुम् आगतः। ब्राह्मणवेषेण विष्णुः एव आगतः। तर्हि सः दानं, तस्य तेजः दृष्ट्वा दानं किं ददामि इति पृच्छति। सः वदति, मह्यं केवलं पदत्रयं, 3 फुट स्थानं, प्लेस् त्रिपदम्। आवश्यकं, त्रिपदम् अपेक्षते इति सः ददाति। अस्तु अहं ददामि इति जलं ददाति। तर्हि सः बहु उन्नतः भविष्यति। तस्य शरीरस्वरूपं बहु विस्तारः भवति। एकेन पादेन सम्पूर्ण भूलोकम् आवृणोति, एकेन पादेन देवलोकं, तृतीयेन पादेन बलिचक्रवर्तेः शिरः तत्र
आवृणोति इति। एवं भूत्वा तस्य सम्पूर्णसृष्टिमेव सः वशं करोति, तस्य मदं नाशयति इति वामनः इति कथा अस्ति। वामनः उन्नतः भवति अन्तिम पदे। बहु तां सुन्दरं, कथामपि धन्यवादः। यदि यदि शक्यते तर्हि वामनस्य विषये पुराणेषु कुत्रापि भागः अस्ति, तदपि पठामः। उसको भी पढ़ सकते हैं। अस्तु, भवतु अस्तु, अद्य धन्यवादः। एतावत् भवतु, धन्यवादः। पुनर्मिलामः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।